जय श्री राम जय हनुमान संकट मोचन कृपा, जय श्री राम जय हनुमान संकट मोचन कृपा निधान। ओम श्री दुर्गा देव्यै नमः, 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 ओम श्री दुर्गा देव्यै नमः। एक कुंदे दुसार धवलाया सुभद्रताया बिना वरदनिद्राया श्वेत पद्माष्टया ब्रह्मच्युत सा मां पातु सरस्वती भगवती निषेधन। ओम श्री परमात्मा, ओम श्री परमात्मा। जय हिंद जय भारत में आप सबका स्वागत है। मैं रामनीश आपसे निवेदन करता हूँ, चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, दानवता को जो नष्ट करे उसके साथ, ज्ञान के साथ, विज्ञान के साथ, परंपरा के साथ, विरासत के साथ, विरास बुद्धि के साथ, विश्वास के साथ, शुभ के साथ, लाभ के साथ, संस्कृति के साथ, सभ्यता के साथ, संस्कार के साथ हम लोग खड़े थे, खड़े हैं और खड़े रहेंगे। हम रहें या ना रहें, ये राष्ट्र रहनी चाहिए, हम रहें या ना रहें, सत्य रहनी चाहिए, हम रहें या ना रहें, सनातन रहनी चाहिए, हम रहें या ना रहें, धर्म रहनी चाहिए। धर्म एक था, एक है और एक ही रहेगा संसार में। जो भी इस संसार में सत्य है वही सनातन है, जो सनातन है वही धर्म है। शुरू करते हैं श्री दुर्गा सप्तशती पाठ का द्वितीय अध्याय संस्कृत में। द्वितीय अध्याय, देवताओं के तेज से देवी का प्रादुर्भाव और महिषासुर की सेना का वध। विनियोग। ओम मध्यम चरित्रस्य विष्णोर्ऋषे महालक्ष्मीर्देवता वृष्णिचन्द्र शाकाम्भरी शक्ति दुर्गा बीजं वायुष्मन्तं यजुर्वेदं स्व रूपं श्री महालक्ष्मी प्रीत्यर्थे मध्यम चरित्र जपे विनियोग ध्यानम। ओम अक्षस्वंग परशुं गदेषु कुलिशं पथ्यं धनुषकण्डिकां दण्डं शक्तिमशिं च चर्मजलस्य घण्टा सुराभाजनं सुलभाशुदर्शनं च दधजी हस्ते प्रसन्नानां सर्वे सुरेभरमिरेर्नेहिं महालक्ष्मी सरोजस्थिताम्। ॐ रं ऋषिवाच देवासुरं भ्रूमध्य पूर्णमध्यस्य सतं पुरा महिषे असुराणाम् मधीपे देवानां च पुरन्दरे तत्रासुरेर्महावीर्ये देवसैन्यं पराजितां जित्वा च सकलान् देवानीन्द्रो अभून्महिषासुर ततः पराजिता देवा पत्ययोनिं प्रजापतिं पुरस्कृत्यस्य गतास्तत्र यत्रेष गरुध्वज यथावृतं तयोद्वन्द्वमहिषासुरमष्टितं त्रिदशा कथयामासुरदेवाभिभवविस्तरम् अत्यन्द्राण्या नीलेन्दुन्द्रीणां यमस्य करुणास्य च अन्येषां चाधिकारान् च त्वयेमिधा सिद्धसि सर्वानिति कृत्वा सर्वे तेन देवगणा भुवि विचरन्ति यदा मत्यार्महिषेण दुरात्मना एते त्वकथितं सर्वमम रारेविचेष्टितं शरणं वः प्रपन्ना अस्मो वदस्तस्य विजेत्यताम् इत्युक्तं निशम्य देवानां वर्चासि मधुसूदन चकार कोपं शुम्भस्य मृगोटकुल लानने लानने ततो अधिको पुनश्च चक्रिणी वदनाद तद निश्चयतां सहेजयो ब्राह्मणः शङ्करस्य च अन्येषां तत्र देवानां चक्रादीनां शरीरतः निर्गतः समूहतेजस्तचेकीयं समगच्छतः अतीव तेजसः कूढं ज्वलन्तमिं पर्वतं ददृश्य सुरास्त्र ज्वाला ज्वालाव्याप्त दिगन्तरम् अतुलम् अतुलं त्वं सदे सर्वदेव सर्वदेव शरीरजन्नम् एकस्थ तद नारे तव्याप्तलोकत्र यत्रे यद भूत्वा तेजस्विनाय सन्खं याम्येन जाम्येन केशा बाहुबो विष्णु तेजसा तेजसा सौम्येन अस्तनमौरिमध्ये चन्द्रेण चाभ्यता वारुणेन च जघ्नोरुनिदम्बस्ते तजा भुवः ब्रह्मणस्तेजसा पादो तदङ्गुल्योर्तेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्मास्तु तथा सम्भूताः प्राजापत्येन तेजसा नैन त्रितयं चक्ये चक्ये तथा पावक तेजसा भ्रूर्वो चो सन्ध्यायो अस्तेजसा सर्वाणां निलज्जस्य च अन्येषां चैव देवानां सम्भवस्तेजसा दिवा ततः समत्य देवानां तेजोराशि समोद्भवां तां विलोक्य मुदं प्रापुरमाणा महिषाश्रिता शूलं शूला द्विनिष्कृत्य ततो तस्य पिनाकधितधिक चक्र च तदा दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ततो तस्य हुतासनः मारुतो तद् वाश्चापं बाणपूर्णे तथेषुधीत् वज्रमिदं सामुत्यपाद्य कलीसात् मराधिपः ततो तस्ये सहस्रस्तः क्षम घण्टा घण्टा मीरावदाताद् गजात् बलादण्डाद्यमो दण्डं पाश्य चाम्बुपर्ति ददो प्रजापतिश्चामालां ततो ब्रह्मा कमण्डलुं समस्तरोमकूपेषु निज रश्मीन् दिवाकर कालस्य तद्वानं शङ्खं तस्यार्शम च निर्मलं क्षीरोदसामलं हार Manjiri cha tathambare Chudamani तथा दिव्ये कुण्डले कटकानि च अर्धचन्द्रा च तभङ्गी केयूरवान् सर्वबाहुषु बाहुषु नूपुरो विमलो तत्त्वतं ग्रीवीयम नोत्तमम् आङ्ग उल्यकारतिनि कर्तनि समस्ता स्वकुलेषु च विश्वं विश्वकर्मा तथा विश्वकर्मा ततो तस्य परशुं चाति निर्बलम् अस्त्रानेकेन कमल पाणि ददानि दशम् अम्लान भङ्गी माली चापरां नास्ति पङ्कजा चाति शोभनं हेमवानवाहन हृदय रत्ना हृदय आध्यात्म पङ्कजं चाति शोभना हेमवानवाहनं लिङ्गरत्ना विदिधानि च दाताभ्यन्यसुरे यापानपातं धनाधिपः शेषस्य शर्वणागेशो महामणि विभूषितं नागहारं ततो नागहारं ददो तस्य धते हिं पृथिवी मीमां अन्नाशार्थो तस्य दते पृथिवी वामां अन्यैरपि सुरेर्देवी भूषणैरायोध्येस्तथा समानिता नाना दोर्चः सारहास्य मुहुर्मुहुः तस्यानादेन घोरेण कृतस्थानमुपुरितभवत् नमः अमाया तातिमत्महता प्रतिशब्दो महानुभूत चक्षुषभ्य सकलं लोका समुद्रस्य चचाल वसुधा दे चेलुं शकलास्य महीधरा ज्योति देवास्य मृगातामुषी सिंहवाहिनीं दृष्ट्वार्जुन एव भक्तिर्नास्ति दृष्ट्वा समस्त संशुद्धः त्रैलोक्ये मम रार्य सैन्यादुखिल सैन्यास्तेषामोत्तरस्थो दायुधा आह किमेदं क्रोधादभ्या महिषासुर अभ्यधायते त्वं शब्दां शेषेर शूरेर्वृतः सदर्श ततो देवी व्याप्तिलोकत्रयां स्वेषां पाद्याक्रान्ते नत भूः किरीटो लिखिताम्बरां क्षोभिताशेषपातालं धनुर्जानि स्वेन तां ततो दिशो भुजसहस्रेण शमन तादं व्याप्तः संशितां ततः प्रभृति युद्धे तथा देवी सुरद्विषां। शस्त्रास्त्र बहुविधा मधुमुक्ति मुक्तेरादिपितादिगवन्तरे महिषासुरसेना सेनादितं महासुरः युद्धे जां रथानामाच्युते शेर्खान् महासुरः अयोध्यात्मिदान् मे सहस्रेण महाहनु पञ्चास्य विजय निरुक्ते शीलोमा महासुर अयुक्तानां शतेर सण्डविरे युद्धे रणे गज त्वानि सहस्राणि गणे परिवारितः वृत्तो मृतो रथानां कोट्या च युद्धे शन्यन्ते विडालाख्ये युतानां च पञ्चाशत् विरयाथायुते यो युद्धे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युद्धशो रक्तनाग हर्ते विरताः यो योर्धो संयुगे तेभ्यः सह तत्र महासुराः कोटिकोटिसहस्रेस्तु रथानां दन्ति तथा हयानां च वृत्तो युद्धे तत्रारमिमिषासुरः तोमरेभिविन्धपालेश्च शक्तिभिर्भिलेस्तथा यो युद्धः संयुगे तेभ्यः खण्डघे वर्षं पश्चितुं केचिन्त क्षेत्रेषु शक्ति केचित् साध्यात्रे देवी खण्डकप्रहारेणस्तु ते तां हन्तो प्रचण्डकुं सापि देवी शतस्थानि सहस्राणि राणि चण्डिका लीलयैव प्राचेच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानामादेवी अस्तु यमान सुरभिः सुरऋषिभिः मुमोचासुरधेर्षि शस्त्रन्यस्य चेश्वरी सोऽपि क्रुद्धोधितसटो देवी वाहन केसरी चाचचारासुरसैन्येषु वनेष्वे हुताशन निःश्वासान् मुमुचे यास्ये युद्धं धाम रणेऽम्बिका तव एव सत्यसंभूता गणा शतसहस्रनययुस्ते परशुभिर्दण्डुपाला श्रीपट्टिशो अनाशयन्तो असुरगणात् देवी शक्त्योपगृहीता अवादन्यन्तो पटहानु गणाशाङ्ग अस्तथा परे मृदाङ्गस्य तथैवान्ये तस्मिन् युध्य महोत्सवे ततो देवी त्रिशूलेन गत्या शक्तिविष्टिभिः खण्डगादिश्य शतशो निजधान महासुरान् पातयामांस चैवान्य घण्टास्वन् विमोहितान् असुरान् भुवि पाशेन वध्वे चान्य कारस्यतः केचिद् द्विधा कृता अस्ति क्षणो अण्डगपात् ते अस्तथापरे विधौ विपोथिता निपातेन गत्या भूषेरते वैमुष्ये केचिद्रुधिरं मुसलेन भृशं हताः केचित् भो मोभिनाः शूलेन वक्षसि निरन्तरा शरेधेन कृत्वा केचिद् जिरे स्वेनानुकारिणा प्राणान् शामुत्यचुच्छत्रदर्शना जनार्दन एषार्चितः बारवच्छिनाशिन् निर्वास्तदापरे श्रांसि पेतुरन्ययामसे मध्ये विदारिताः किञ्चिदनदे पेतुरुपिमासुरा एकवारे चरणाः केचिद्वेभ्यः द्विधा कृताः छिन्ने अपि चान्ये शिरसि पतिताः पुनरुत्थिताः कन्धायो योयोर्धेर्ये गृहीत परमायुधा नानुतिश्चापते तत्र युद्धे तुर्यल्याश्रिताः कान्धारिषेण शीर्षः खण्डगाशाख्ये पृष्ठपान्ययः तिष्ठिते भासान्नतो देवी मन्ये महासुराः पतितो रथनागार्ष्ये सुरेश वसुन्धरा अगम्या शाववत्रतः यत्रा वृत्यस्य महारणः सोनिरेतोधा महानतः सद्यस्तत्र प्रसोऽसुभिः मध्ये चाशुरसैन्य वारणासुरवाजिनां तच्छैने धर्माशून्ये प्रा तथाम्बिके नित्ये चयं परा ब्रह्मणि दारु महाचयं स च सिंहो महानाद मृत्यो जयन्ति केशिरे शरीरेभ्यो नामरारीणां शून्ये बेचिन्यति दिव्या गणेश तथैश्च कृता युद्धे महासुरे तथेषां तुतो सुरदेवाः पुष्पवेष्टमुच्चोदिष्पि। ॐ इति श्रीमार्कण्डेय पुराणे शर्वाणिके मन्वन्तरे देवी महात्म्ये महासुरासैन्य वधो नाम द्वितीयोऽध्यायः। उवाच श्लोकः 68। एवमादितः 173। इस प्रकार से द्वितीय अध्याय पूर्ण हुआ। आप सबको सत सत नमन। जय श्री हरि, जय श्री हरि, जय श्री हरि।